अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभम् जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभा माधवं श्रीधरं राधिकाराधितम् अच्युतं केशवं सत्यभा माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्ददे इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दजं सन्ददे विष्णवे जिष्णवे शङ्किने शक्रिणे रुक्मिणि रागिणे जानकी जानये वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसि निवंशिनेते नमः वल्लवी वल्लभायार्चितायात्मने कंसविध्वंसिने वंशिने ते नमः कृष्णगोविन्द हे रामनारायण श्रीपते वासुदेवाजितनिश्रीनिधे अच्युतानन्द हे माधवादोक्षज द्वारकानायका द्रौपदीरक्षका अच्युतानन्द हे माधवादोक्षजा द्वारकानायका द्रौपदीरक्षका अच्युतानन्द हे माधवादोक्षज द्वारका नायका द्रौपदीरक्षका राक्षसा क्षोभिता सीताया शोभित दण्डकारण्यभूपुण्यताकारणः कारणः लक्ष्मिनेविते वानरैः सेवितो अगस्त्यसंभूजितो राघवा पातु मां लक्ष्मणे नान्वितो वानरै सेवितो अगस्त्यसंभूजितो राघवा पातु मां धेनुकारिष्टकानिष्टिकृदुद्वेषिदुः केशिहा वादकः पूतना कोपः सूरजाल्केलनो बालगोपालकः पातु मां सर्वदा विद्युदुदु योतवत् पस्फुरदुवासनं प्रावुढं बोधवतु प्रोलसद्विग्रहम् वन्यया मालया शोभितोरस्थलं गिद्वयं वारिजाक्षं भजे कुन्तलै भ्राजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयो यूरकं कङ्कनप्रोज्वलम् किङ्किनी मञ्जुलं श्यामलं तम्भजे स्याष्टकं यपटे दिष्टदं प्रेमता प्रत्यहं पुरुषः सस्रुहम् वृत्ततः सुन्दरं कर्तुविष्पम्बरः तस्य वश्यो हरिरार्जिते सत्वरम् अच्युतं केशवं रामनारायणं दामोदरं वासुदेवं हरिम् अच्युतं केशवं रामनारायणं दामोदरं वासुदेवं हरिम्